इदं सुरूपं तथा वा कलत्रं यशश्चारुचित्र धनं मेरुतुल्यम् मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम् प्रमाणं प्राणनिलयः प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरातिगः तत्र प्रमाणम् इत्याद्यं नाम प्र उपसर्गपूर्वक माङ् धातोः भावे ल्युट् प्रत्यये प्रमाणम् इति शब्दो भवति नपुंसकलिङ्गशब्दः भगवत्स्वरूपं प्रमाणेन प्रमीयते इति कृत्वा प्रमाणभूताः ये वेदाः तत्तादात्म्यारोपं कृत्वा प्रमाणम् इति भगवान् व्यवह्रियते। इदं तु करणे ल्युट् इति पक्षे भावे ल्युट् इति पक्षे प्रमाणम् इति शब्देन प्रमा ज्ञानम् उच्यते। तर्हि बोधस्वरूपत्वात् भगवान् प्रमाणम् इति शब्देन स्वीक्रियते। प्रज्ञानं ब्रह्म इति श्रुतेः। तथा च प्रमाणाय नमः इति भगवत्स्तुतिः भवति। प्राणनिलयः इति द्वितीयं। प्राणानां निलयस्थानं निलयो नाम निलीयते यस्मिन् इति निलयः विलयस्थानम् इत्यर्थः। जीवानां सर्वेषां कर्मपरिसमाप्तौ प्रारब्धपरिसमाप्तौ संहर्ता भवति भगवान् इति प्राणनिलयः इति अथवा प्राणानाम् आश्रयस्थानम् इत्यर्थेपि निलयशब्दः योजयितुं शक्यते। प्राणनिलयः इत्येव शब्दो लभ्यते। प्राणानां निलयः प्राणनिलयः इत्येव सर्वथापि विग्रहो वक्तव्यः। प्राणनिलयाय नमः। प्राणभृत् इति तदनन्तरं प्राणान् बिभर्ति इति प्राणभृत्। प्राणशब्देन इन्द्रियाण्यपि स्वीकर्तुं शक्यन्ते। तानि सर्वाणि बिभर्ति परिपालयति पोषयति इति प्राणभृत्। डुभ्रन्य धारणपोषणयोः इति धातोः क्यप् प्रत्ययः तुगागमश्च भवति। प्राणभृते नमः। तदनन्तरं प्राणजीवनः इति प्राणधातोः अच् प्रत्यये प्राणाः इति शब्दः प्रथमं कर्तव्यः। एवमेव जीवधातोः कर्तरि ल्युट् प्रत्यये जीवनः इति लभ्यते। प्राणाख्यैः पञ्चभिर्वायुभिः प्राणिनां जीवनं करोति भगवान् इति कृत्वा प्राणजीवनः इति भगवान् स्तूयते। प्राणजीवनाय नमः। तदनन्तरं तत्त्वम् इति परमार्थसद्रूपम् इत्यर्थः। यत् कालत्रयेण अबाध्यं कालत्रयाबाध्यं तत् तत्त्वम् अनारोपितं रूपं तत्त्वम् इत्युच्यते। तस्य भावस्तत्त्वं तदिति सर्वं तदिति परमात्मा इति गीतायां वर्तते। तत्त्वदर्शिनः इत्यत्र भगवत्पादैस्तथैव व्याख्यातं। तथा च परमार्थसद्रूपः परमात्मा इत्यर्थे अर्थमादाय भगवान् स्तूयते तत्त्वम् इति शब्देन। तत्त्वाय नमः। तत्त्ववित् इति तदनन्तरं तत्त्वं वेत्ति इति तत्त्ववित् इति विदधातोः क्युबन्तशब्दः अयं भगवतः सर्वज्ञत्वात् अनावृत त्वप्रकाशस्वरूपत्वात् भगवान् सर्वं वेत्ति तत्त्वं वेत्ति सर्वस्य पदार्थस्य तत्त्वं वेत्ति इति कृत्वा तत्त्ववित् इत्युच्यते। तत्त्वविदे नमः। एकात्मा इति तदनन्तरं एकश्चासौ आत्मा चेति एकात्मा आत्मा वा इदमेक एव अग्र आसीत् इत्यादि ऐतरेयोपनिषद्वाक्यम् अत्र प्रमाणं भवति। एकमेवाद्वितीयम् इति श्रुतेः आत्मस्वरूपस्य भगवत्स्वरूपस्य एकात्मकत्वम् उक्तं भवति। अनेकत्वं निवारितं भवति इति कृत्वा एकात्मा भगवान् इति स्तूयते। एकात्मने नमः। जन्म मृत्युजरातिगः इति अन्तिमं नाम। जन्म च मृत्युश्च जन्म मृत्यु जरा च जन्म च मृत्युश्च जरा च जन्म मृत्युजराः ताः अतीत्य गच्छति तेभ्यः अतीतो भवति। जन्म मृत्यु जरादयः भावविकाराः संसाराधीनानां भवति। शरीरभाजां भवति न केवलस्य भगवत्स्वरूपस्य इति कृत्वा एतान् विकारान् तीर्त्वा ततोप्यतीतं स्थानं भजति भगवान् इति जन्म मृत्युजरातिगः इति
स्तूयते न जायते म्रियते वा कदाचित् नायं भूत्वा अभविता वा न भूयः इत्यादि स्मृतेः जनधातोः मनिन् प्रत्यये जन्मशब्दः मृङ् धातोः युक् प्रत्यये मृत्युशब्दः जुरुष वयोहानौ इति धातोः जराशब्दः अति इत्युपसर्गपूर्वक गमधातोः डप् प्रत्यये अतिगः इति शब्दः एवम् एतान् शब्दान् कृत्वा समासः कर्तव्यः जन्म मृत्यु जरातिगः इति लभ्यते तस्मै जन्म मृत्यु जरातिगाय नमः इति चतुर्थ्यां प्रयोक्तव्यम्।